प्रियाः अन्तेवासिनः, ई-स्नातकोत्तर संस्कृत पाठशालायां भवतां समेषां स्वागतम्। अद्य वयं पाठ्यक्रमस्य पञ्चमपत्रान्तर्गतं मेघदूतमाधृत्य अध्ययनं करिष्यामः। मेघदूतस्य पूर्वमेघे 25 श्लोकादारभ्य 32 श्लोकं यावत् पाठ्यक्रमः अस्मिन् पाठ्यांशे निर्दिष्टः। अस्मिन् पाठ्यक्रमे वयम् आदौ 25 श्लोकस्य पाठं, ततः तस्य सन्दर्भः, ततः परं तस्य अन्वयः, प्रसंगः, ततः परं श्लोकान्तर्वर्तीनां पदानां व्याख्या, ततश्च भावार्थः, ततः परं कोशव्याकरण अलङ्कारादि बोधम् इत्यादि विषयान् तदन्तर्गततया वयं पठिष्यामः। ततः परं 26 श्लोकः, तस्य सन्दर्भः, तस्य प्रसंगः, अन्वयः, भावार्थश्च, ततः परं 27 श्लोकस्य प्रसंगः, अन्वयः, भावार्थश्च, 28 श्लोकस्य प्रसंगः, अन्वयः, भावार्थश्च, 29 श्लोकस्य प्रसंगः, अन्वयः, भावार्थश्च, 30 श्लोकस्य प्रसंगः, अन्वयः, भावार्थश्च, 31 श्लोकस्य प्रसंगः, अन्वयः, भावार्थश्च, ततः परं 32 श्लोकस्य प्रसंगः, अन्वयः, भावार्थश्च इति एवं क्रमेण एतेषां श्लोकानां विषयानेव वयमत्र पठिष्यामः। अन्ते च येषां श्लोकानां नाम 25 श्लोकतः आरभ्य 32 श्लोकं यावत् एतेषां श्लोकानां सारार्थमपि वयं पठिष्यामः। एतेषां श्लोकानां पाठात् पूर्वम् इदानीम् अस्य पाठ्यांशस्य प्रस्तावना एवं तावत् भवितुम् अर्हति। इतः पूर्वं श्लोकेषु यक्षस्य उपदेशानुसारेण मेघः यत्र यत्र गतवान् तत्र तत्र मेघस्य उपस्थितिः कालिदासवर्णनानुसारेण अत्र सन्निहिता वर्तते। इदानीम् अस्मिन्नेव पाठे विशेषतः दशार्णदेशस्य वर्णनं, ततश्च मेघस्य उज्जयिनी नगरीगमनम्, उज्जयिन्याम् उदयन कथायाः प्रसंगान्तर्गततया वर्णनं, तत्र च उज्जयिन्याः अपूर्व शोभावर्णनं, निर्विन्ध्यानद्याः वर्णनं, क्षिप्रानद्याः वर्णनम् इति एवं भूताः प्रमुखविषयाः अस्मिन्नेव पाठ्यांशे निर्धारितेषु पद्येषु आगमिष्यन्ति। तान् वयमत्र तत्तत् श्लोकानुसारेण क्रमशः अत्र पठिष्यामः। तत्रादौ 25 श्लोकः। आदौ 25 श्लोकस्य पाठः। तेषां तीक्षु प्रथितविदिशा लक्षणां राजधानी गत्वा सद्यः फलमविकलं कामुकत्वस्य लब्धा तीरोपान्तस्तनितसुभगं पास्यसि स्वादुयस्मात् सभ्रूभङ्गं
मुखमिव पयो वेत्रवत्याश्चलोर्मि। इदानीम् अस्य श्लोकस्य सन्दर्भं पश्यामः। अयं श्लोकः महाकवि कालिदास विरचितात् मेघदूतस्य पूर्वमेघात् समुद्धृतः अस्ति। अत्र दशार्णदेशस्य राजधान्याः वर्णनं कविना कृतमस्ति। प्रसङ्गः: यक्षः अत्र मेघं कथयति यत् दशार्णदेशस्य राजधानी विदिशा भवतः मार्गे यदा आगमिष्यति तदा त्वं तस्याः विलासपूर्णं फलं नूनमेव प्राप्स्यसि, किंच तस्याः वैभवेन परिचितो भविष्यसि। तत्रैव च वेत्रवत्याः नद्याः जलमपि त्वं पास्यसि इत्येव वर्णनमत्र विद्यते। अथ अस्य श्लोकस्य अन्वयः। दिक्षु प्रथितविदिशा लक्षणां तेषां राजधानीं गत्वा सद्यः कामुकत्वस्य अविकलं फलं लब्धा यस्मात् स्वादु चलोर्मि वेत्रवत्याः पयः सभ्रुभंग मुखमिव तीरोपान्तस्तनितसुभगं पास्यसि। इदानीम् अस्य श्लोकस्य पदव्याख्या। दिक्षु अर्थात् दिशासु, प्रथितविदिशा लक्षणाम् अर्थात् प्रसिद्ध विदिशा इति नामधेयां, तेषाम् अर्थात् दशार्णानां राजधानीं प्रधाननगरीं गत्वा प्राप्य सद्यः त्वरितं कामुकत्वस्य नाम विलासितायाः अविकलं सकलं अखण्डं वा फलं प्रयोजनं लब्धा लप्स्यसे इति भावः। यस्मात् नाम कारणात्, स्वादु मधुरं, चलोर्मि तरंगयुतं, वेत्रवत्याः नाम वेत्रवती नाम सरितः, पयः नाम जलं, सभ्रूभंगं भ्रूकुटीयुक्तं, मुखमिव आननमिव, तीरोपान्तस्तनितसुभगं नाम तटप्रदेशगर्जितसुन्दरं यथा तथा पास्यसि अर्थात् पानं करिष्यसि इति भावः। इदानीम् अस्यैव श्लोकस्य अयं तावद् भावार्थः। दशार्णदेशस्य राजधानीं विदिशां प्राप्य मेघः वेत्रवत्याः जलं पीत्वा कान्ताधरपानसुखं प्राप्स्यति इति तर्कयन् यक्षः मेघं वदति, हे मेघ, दिशासु प्रसिद्धा विदिशा इति नामधेयां दशार्णदेशस्य प्रधाननगरीं प्राप्य त्वं शीघ्रमेव विलासितायाः सम्पूर्णं फलं प्राप्स्यसि। यस्मात् कारणाच्च त्वं मधुरं तरंगितं वेत्रवत्याः नाम कस्याश्चन प्रसिद्धायाः नद्याः पानीयं भ्रूकुटीयुतं कस्याश्चिन्नायिकायाः अधरमिव तटप्रान्ते मधुरगर्जनोत्तरं पास्यसि। अर्थात् वेत्रवत्याः जलपानेन नायिकायाः अधरपानमिव त्वं सुखम् अनुभविष्यसि इति भावः। इदानीम् अस्यैव श्लोकस्य छन्दोलङ्कारकोशव्याकरणादिबोधं जानीमः। अत्र मन्दाक्रान्तात् छन्दः वर्तते। अस्य लक्षणं मन्दाक्रान्ता जलधिषडगैर्भौ नतौ तात् गुरु चेत्। अत्र मेघस्य नायकरूपेण वेत्रवत्याश्च नायिकारूपेण समारोपात्, नायिकारूपेण व्यवहार समारोपात् समासोक्तिः अलङ्कारः स्पष्टः। इदानीं कामुकत्व इति पदस्य कोशरूपं पश्यामः। विलासी कामुकः कामी स्त्रीपरो रतिलम्पटः इति शब्दार्णवः। व्याकरणं तत्र समासः। चलोर्मि इति पदस्य चला ऊर्मिः यस्य तत् इति बहुव्रीहिः। सभ्रूभङ्गम् इत्यत्र भ्रुवोः भङ्गः भ्रुभङ्गः भ्रुभङ्गेन सहितं सभ्रूभङ्गं तत्। अत्र प्रसादः गुणः, वैदर्भी रीतिः, विप्रलम्भशृङ्गारश्चेति काव्यतत्त्वानि। इदानीं षड्विंशः श्लोकः पठ्यते। नीचैराख्यं गिरिमधिवसेत् तत्र विश्रान्तिहेतोः त्वत्सम्पर्कात् पुलकितमिव प्रौढपुष्पैकदम्बैः यः पण्यस्त्री रतिपरिमलोद्गारिभिर्नागराणाम् उद्दामानि
प्रथयति शिला वेश्मभिर्यौवनानि। अत्र नीचैः इति पर्वतस्य वर्णनं तावत् मुख्यः प्रसङ्गः। इदानीम् अस्य श्लोकस्य अयं तावत् अन्वयः। तत्र विश्रामहेतोः प्रौढपुष्पैः कदम्बैः त्वत्सम्पर्कात् पुलकितम् इव नीचैः आख्यं गिरिम् अधिवसेः। यः पन्यस्त्री रतिपरिमलोद्गारभिः शिलावेश्मभिः नागराणाम् उद्दामानि यौवनानि प्रथयति। इदानीम् अस्यैव श्लोकस्य भावार्थं शृणुमः। अत्र यक्षो मेघं कथयति यत् दशान्नदेशस्य राजधान्याः पार्श्वे नीचैः इति पर्वते भवान् विश्रामाय किञ्चित् कालं तिष्ठतु। हे मेघ, तत्र विदिशायाः समीपे अध्वश्रमापनयनाय विकसितप्रसूनैः नीपवृक्षैः भवत्संसर्गात् रोमाञ्चिते नीचैः इति पर्वते वासं कुर्याः। तस्मिन् पर्वते कन्दरेषु नागरिकाः निशीथसमये वारस्त्रीभिः समं विहरन्ति। अतः एतादृशस्य पर्वतस्य दर्शनाभिलाषी त्वं किञ्चित् कालपर्यन्तं तस्मिन् नीचैः पर्वते स्वक्लान्तिम् अपसारय इति भावः। अत्र तदेव मन्दाक्रान्तात् छन्दः प्रसादो गुणः वैदर्भीरीतिश्च पुलकितमिव इत्यत्र उत्प्रेक्षालङ्कारः स्पष्टः। इदानीं 27 श्लोकं पठामः। विश्रान्तः सन् व्रजनगनदीतीरजातानि सिञ्चन् उद्यानानां नवजलकणैः यूथिका जालकानि गण्डस्वेदापनयनरुजा क्लान्तकर्णोत्पलाना उद्दा छायादान क्षणपरिचितः पुष्पलाविमुखाना। इदानीम् अस्यैव श्लोकस्य अयं तावत् अन्वयः। मेघ विश्रान्तः सन् वननदीतीरजातानि उद्यानानां यूथिकाजालकानि नवजलकणैः सिञ्चन् गण्डस्वेदापनयनरुजा क्लान्तकर्णोत्पलानां पुष्पलाविमुखानां छायादानात् क्षणपरिचितः व्रज। इदानीम् अस्यैव श्लोकस्य भावार्थं पश्यामः। अत्र यक्षः मेघं कथयति यत् नीचैः इति पर्वते विश्रान्तः सन् त्वं पुष्पचयनरतानां कामिनीनां मुखेषु स्वच्छायां पातयन् क्षणिकपरिचयानन्तरं ततः शीघ्रं गच्छ। हे मेघ, नीचैर्गिरौ विश्रम्य नवीनजलेन यूथिकाकुसुममुकुलानि सिञ्चन् तत्र उद्यानेषु कपोलस्वेदनिवारणश्रमेण सञ्जातया पीडया ग्लानकर्णकुवलयाभ्यः कुसुमावचयरताभ्यः छायाप्रदानेन क्षणं विरम्य ततः अग्रे गच्छ। अर्थात् नीचैः आख्ये पर्वते विद्यमानानां कुसुमचयनव्यापारश्रमक्लान्तानां कामिनीनां मुखे शीतलां छायां पातयन् ततः गच्छ इति भावः। अत्र स्वाभाविकवर्णनत्वात् स्वभावोक्तिः अलङ्कारः, तदेव मन्दाक्रान्तात् छन्दः, प्रसादो गुणः, वैदर्भी च रीतिः, विप्रलम्भशृङ्गारः अत्र व्यङ्ग्यः। इदानीम् 28 श्लोकं पठामः। वक्रः पन्था यदपि भवतः प्रस्थितस्योत्तराशां सौधोत्सङ्गप्रणयविमुखो माश्मभूरुज्जयिन्याः विद्युद्दामस्फुरितचकितैस्तत्र पौराङ्गनानां
यदि न रमसे लोचनैर्वञ्चितोऽसि। इतः मेघस्य मार्गः यद्यपि किंचित् वक्रः तथापि वक्रः सन्नपि स एव मार्गः मेघेन उरीकर्तव्यः इति यक्षस्य मेघं प्रति उपदेशः। इदानीम् अस्यैव श्लोकस्य अन्वयं पश्यामः। उत्तरासां प्रथितस्य भवतः पन्था यद्यपि वक्रः उज्जयिन्याः सौधोत्सङ्गप्रणयविमुखः मा स्म भूः तत्र विद्युद्दामस्फुरितचकितैः लोलापाङ्गैः पौराङ्गनानां लोचनैः यदि न रमसे तर्हि वञ्चितः असि। अत्र मेघं प्रति यक्षः कथयति यद्यपि इतः उत्तरस्यां दिशि गमनेन तव मार्गः उज्जयिनीं गन्तुं वक्रो भविष्यति तथापि त्वं नूनमेव तत्र गत्वा तदनन्तरम् अलकापुरीं प्रति प्रस्थितो भव। सा च उज्जयिनी कीदृशी वर्तते इत्यपि यक्षः वदति। हे मेघ, तत्र अगमनेन विद्युत्स्फुरणभीतैः चञ्चलकटाक्षैः नागरिकललनालोचनैः त्वं नैव अवलोकितः स्याः चेत् तव जन्म अपि निष्फलं स्यात्। अर्थात् यदि उज्जयिनीं गत्वा तत्र कामिनीनां चञ्चलनेत्रैः त्वं न रमसे तदा तव जन्म विफलं निरर्थकम् एव इति भावः। अत्र अनुप्रासः अलङ्कारः स्पष्टः, मन्दाक्रान्ताच्छन्दः, प्रसादो गुणः, वैदर्भीरीतिः, विप्रलम्भशृङ्गारश्च। इदानीम् 29 श्लोकस्य पाठं कुर्मः। वीचिक्षोभस्तनितविहगश्रेणिकाञ्चीगुणायाः संसर्पन्त्यास्तनितसुभगं दर्शितावर्तनाभेः निर्विन्ध्यायाः पथि भवरसाभ्यन्तरः सन्निपत्य स्त्रीणामाद्य प्रणयवचनं बिभ्रमो हि प्रियेषु। स्त्रीणामाद्यं प्रणयवचनं बिभ्रमो हि प्रियेषु। इदानीम् अस्य श्लोकस्य अन्वयः। पथि वीचिक्षोभस्तनितविहगश्रेणिकाञ्चीगुणायाः स्खलितसुभगं संसर्पन्त्याः दर्शितावर्तनाभेः निर्विन्ध्यायाः सन्निपत्य रसाभ्यन्तरः भव हि स्त्रीणां प्रियेषु विभ्रमः आद्यं प्रणयवचनम्। इदानीम् अस्यैव श्लोकस्य भावार्थं कुर्मः। अत्र यक्षः मेघं कथयति यत् तव मार्गे निर्विन्ध्या नदी प्रेमभावं प्रकटयित्री यदा आगमिष्यति तदा तस्याः प्रीतिरसस्य आस्वादम् अवश्यमेव कुर्याः। हे मेघ, यस्याः तरङ्गचलनेन शब्दायमानाः पक्षिणः रसानुगुणाः वर्तन्ते, उपस्खलनेन मनोहरं प्रवहन्त्याः नाभिसदृशं जलभ्रमं दर्शयन्त्याः कामिनीसदृश्याः तस्याः निर्विन्ध्यायाः त्वं पथि रसम् अनुभव। यतो हि कामिनीनां कान्तेषु विलासप्रदर्शनमेव प्रथमं प्रार्थनावाक्यं भवति। अर्थात् कामिनीसदृश्याः निर्विन्ध्यायाः जलग्रहणेन त्वं तस्याः अन्तरङ्गः भविष्यसि। सा त्वां प्रति यां शृङ्गारचेष्टां प्रकटयिष्यति तामेव त्वं प्रथमं प्रणयवाक्यम् अवेहि इति भावः। अत्र निर्विन्ध्यामेघयोः नायिकानायकव्यवहारसमारोपात् समासोक्तिः अलङ्कारः स्पष्टः। अत्र तदेव मन्दाक्रान्ताच्छन्दः, प्रसादो गुणः, वैदर्भीरीतिः, विप्रलम्भशृङ्गारश्च व्यङ्ग्यः। इदानीं 30 श्लोकं पठामः। वेणीभूतप्रतनुसलिला सावती तस्य सिन्धुः पाण्डुच्छाया तटरुहतरु भ्रंशिभिर्जीर्णपर्णैः।
सौभाग्यं ते सुभगविरहावस्थया व्यञ्जयन्ति कार्श्यं येन त्यजति विधिना सत्वैवोपपाद्यः। इदानीम् अस्यैव श्लोकस्य अन्वयः। सुभग वेणीभूत प्रतनुसलिला तटरुहतरुभ्रंशिभिः जीर्णपर्णैः पाण्डुच्छाया अतितस्य ते सौभाग्यं विरहावस्थया व्यञ्जयन्ति असौ सिन्धुः येन विधिना कार्श्यं त्यजति स त्वया एव उपपाद्यः। इदानीम् अस्य श्लोकस्य भावार्थं कुर्मः। अत्र यक्षः निर्विन्ध्यायाः विरहावस्थां वर्णयन् तन्निराकरणाय मेघं कथयति यत् त्वया तथैव उपायः करणीयः येन उपायेन तस्याः कार्श्यम् अपसरेत्। हे मेघ, सा निर्विन्ध्या नदी त्वद्वियोगात् वेण्याकार स्वल्पजला सञ्जाता यस्मात् तटोत्पन्नवृक्षाणां शुष्कपत्रैः सा पीतवर्णा सती तव सौभाग्यम् अभिव्यनक्ति। अतएव सा केनोपायेन अपि कार्श्यं दुर्बलतां वा परित्यजेत् तथैव उपायः भवता विधातव्यः। अर्थात् तस्याः दुर्बलता निवारणाय यत्किमप्युचितं तदेव करणीयम् इति भावः। अत्र लिङ्गसाम्येन निर्विन्ध्यायां नायिकायाः मेघे च नायकस्य व्यवहार समारोपात् समासोक्तिः अलङ्कारः। अत्र तदेव मन्दाक्रान्तात् छन्दः प्रसादो गुणः वैदर्भीरीतिः विप्रलम्भ शृङ्गारः रसः इति। इदानीम् 31 श्लोकस्य पाठं कुर्मः। प्राप्यावन्ति नुदयन कथा कोविदग्रामवृद्धान् पूर्वोदिष्टामनुसरपुरीं श्रीविशालां विशालां स्वल्पीभूते सुचरितफले स्वर्गिणां गाङ्गतानां शेषैः पुण्यैः हृतमिव दिवः कान्तिमत्खण्डमेकम्। इदानीम् अस्यैव श्लोकस्य अन्वयं पश्यामः। उदयनकथा कोविदग्रामवृद्धान् अवन्तीन् प्राप्य सुचरितफले स्वल्पीभूते गां गतानां स्वर्गिणां शेषैः पुण्यैः हृतं कान्तिमत् एकं दिवः खण्डम् इव पूर्वोद्दिष्टां श्रीविशालां पुरीम् अनुसर। अत्र अयं तावत् अस्य श्लोकस्य भावार्थः। अत्र यक्षः कथयति यत् हे मेघ, निर्विन्ध्यायाः अनन्तरं त्वम् अवन्तीं प्रति यास्यसि यत्र वृद्धाः वासवदत्ता उदयन प्रेमकथाज्ञाने प्रवीणाः सन्ति। हे मेघ, यत्र ग्रामवृद्धाः उदयनकथा विज्ञाः सन्ति एतादृशीम् अवन्तिपुरीं प्राप्य त्वम् अवश्यमेव पुण्यफलं प्राप्स्यसि। यतो हि सा नगरी पृथिव्यां स्वर्गगतानां पुण्यजनानां पुण्यैः आनीता वर्तते। तस्मादेव च अत्र स्वर्गखण्डमेकं देदीप्यमानमिव सा प्रतिभाति। एतादृशीं नगरीम् अवलोकयितुं त्वया अवश्यमेव उज्जयिनी गन्तव्या। अर्थात् अवन्तिपुरी पृथिव्यां स्वर्गसदृशी पुण्यफलैः युक्ता वर्तते। अतः तां नूनमेव पश्य इति भावः। अत्र श्रीविशालां विशालाम् इत्यत्र शब्दविच्छितिः। दिवः खण्डमिव इत्यत्र उत्प्रेक्ष्य अत्र तदेव मन्दाक्रान्तात् छन्दः वैदर्भीरीतिः प्रसादो गुणः विप्रलम्भ शृङ्गारश्च रसः। इदानीं 32 श्लोकं पठामः। दीर्घीकुर्वन् पटुमदकलं कूजितं सारसाना प्रत्यूषेषु स्फुटितकमला मोदमैत्री कषायः यत्र स्त्रीणां हरति सुरतग्लानि मंगानुकूलः क्षिप्रावातः प्रियतमैव प्रार्थना चाटुकारः। अयं तावत् अस्य श्लोकस्य अन्वयः। यत्र प्रत्यूषेषु पटुमदकलं सारसानां कूजितं
दीर्घीकुर्वन् स्फुटितकमलामोदमैत्रीकषायः अङ्गानुकूलः शिप्रावातः प्रार्थनाचाटुकारः प्रियतमः इव स्त्रीणां सुरतग्लानिं हरति। इदानीम् अस्य श्लोकस्य भावार्थः। अत्र यक्षः वदति यत् उज्जयिन्यां शिप्रा नदी विद्यते, यस्याः वैभवं प्रातः काले वायुसंयोगेन अपूर्वं भवति। हे मेघ, तत्र उज्जयिन्यां प्रातः कालेषु प्रस्फुटम् अव्यक्तमधुरं पक्षिणां रूपं विस्तारयन् विकसित कमलपरिमल संपर्कसुरभिः शरीरानुकूलः शिप्रा नदी पवनः समागम याचना विषये प्रियवचन प्रयुक्ता दैतः इव कामिनीनां संभोग खेदं निवारयति। अर्थात शिप्रा नद्याः वायुः पुनः सुरतार्थं प्रियवचन चाटुकारः वल्लभः इव नारीणां सुरतग्लानिं हरति इति। कान्तानुनयेन पूर्वं रतिखेदं विस्मृत्य नार्यः वल्लभाविलासं सफलयन्ति इति भावः। अत्र प्रकृतशिप्रा पवनस्य अप्रकृतप्रियतमेन सह संभावनया उत्प्रेक्षालङ्कारः। तदेव मन्दाक्रान्ताच्छन्दः वैदर्भीरीतिः प्रसादो गुणः विप्रलम्भशृङ्गारश्च रसः। इदानीम् अस्मिन् पाठ्यांशे पठितानां श्लोकानां सारार्थः प्रस्तूयते। जानन्ति एव भवन्तः अयं तावत् पाठः दशार्णदेशवर्णनप्रसङ्गादेव आरब्धः। अस्मिन् पाठ्यांशे आदौ एव यक्षः मेघं प्रति वदति, हे मेघ, त्वया अवश्यं दशार्णदेशः गन्तव्यः। दशार्णदेशस्य वैभवं वीक्ष्य ततः परं नीचैः इति नाम्नि पर्वते कतिपयक्षणेभ्यः अवश्यमेव त्वम् अधिवसेः। यतो हि नीचैः पर्वते भवतः उपस्थित्या अवश्यमेव तत्र स्थितानां कामिनां कामिनीनां च अवश्यमेव सुरतग्लानिः हृता भविष्यति। ततः परं निर्विन्ध्या नदीम् अवश्यमेव त्वं गच्छेः। सा निर्विन्ध्या नदी त्वां पतिरूपेण प्राप्य अथ च तां त्वं पत्नीरूपेण प्राप्य तस्याः स्पर्शं कृत्वा तस्याः जलम् आचम्य परिचुम्ब्य च तत्र कतिपय क्षणान् व्यतीत्य ततः परम् अग्रे अवश्यं गच्छेः। ततः परम् उज्जयिनी मार्गेण अलकापुरीं प्रति गमनं यद्यपि तव कृते किंचित वक्रम स्यात्, अर्थात तेनैव मार्गेण गमनेन तव पंथा यद्यपि किंचित वक्रः प्रतीयेत, तथापि उज्जयिनीम् अवश्यमेव गत्वा ततः अग्रेसर। इयम् उज्जयिनी अवन्तिपुर्यां विशिष्टा नगरी वर्तते। अत्रत्याः जनाः, अत्रत्याः विद्वांसः पंडिताः सर्वे उदयनकथा प्रवीणाः सन्ति। उदयनकथायां ते विज्ञाः अवश्यमेव सन्ति। तथा भूताम् उज्जयिनीं गत्वा अवंतिपुरीं च प्राप्य तत्रत्यां शोभां तत्र विलोक्य ततः अग्रेसर। यक्षः मेघं प्रति वदति, हे मेघ, यदि त्वम् उज्जयिनीं न गच्छसि तर्हि तव जीवनमेव निष्फलमिति अवधेयम्। अवंतिपुर्यां विद्यमानान्
कोविदान् विलोक्य तत्रत्यां भूमिं च संस्पृश्य निर्विन्ध्या नदीं च अतिक्रम्य ततः अग्रेसर। इयं तावत् अवन्तिपुरी भूमौ स्वर्गखण्डमिव वर्तते। क्षीणे पुण्ये मर्त्यलोकं विशन्ति इति गीतावचनानुसारेण ततः स्वर्गात् आगतैः पुण्यलोकैः आनीतं पुण्यखण्डमिव इयम् अवन्तिपुरी वर्तते। तां च भूमिं स्पृष्ट्वा ततश्च क्षिप्रानद्याः प्रातःकालीनं पवनं परिसेव्य ततः अग्रेसर इति अयं तावत् एतेषां श्लोकानां सारसंक्षेपः। अद्य इममेव पाठ्यांशं पठित्वा अत्रैव अवसानं कुर्मः। धन्यवादः। नमो नमः।